देवी त्वया बाष्कलदुर्मुखादि दैत्येषु वीरेषु रणे हतेषु। सद्वाक्यतस्त्वामनुनेतु कामो मोघप्रयत्नो महिषश्चुकोप। त्वां कामरूपः खुरपुच्छशृङ्गैर्नानास्त्रशस्त्रैश्च वृषं प्रहर्ता गर्जन् विनिन्दन् प्रहसन् धरित्रीं प्रकम्पयंश्चासुरराड् युयोध। जपारुणाक्षी मधुपानतुष्टा त्वं चारिनारेर्महिषस्य कण्ठं छित्त्वा शिरो भूमितले निपात्य रणाङ्कनस्था विबुधैस्तुता भूः। मातस्त्वया नो विपदो निरस्ता अशक्यमन्यैरिदमद्भुताङ्गीं ब्रह्माण्डसर्गस्थितिनाशकर्त्रीं कस्त्वां जयेत्केन कथं कुतो वा। विद्यास्वरूपासि महेशि यस्मिन् स वै परेषां सुखदःखविश्च त्वं वर्तसे यत्र सदाप्यविद्या स्वरूपिणी सत्त्वधमः पशुः स्यात्। कृपाकटाक्षास्तव देवि यस्मिन् पतन्ति तस्यात्मजवित्तदाराः यच्छन्ति सौख्यं न पतन्ति यस्मिन् त एव दुःखं तदतेस्य नूनम्। पश्याम नित्यं तव रूपमेतत् कथाश्च नामानि च कीर्तयाम। नमाम मूर्ध्ना पदपङ्कजे ते स्मराम कारुण्यमहाप्रवाहम्। त्वमेव मातासि दिवौकसां नो नान्या द्वितीया हितदानदक्षा अन्ये सुता वा तव सन्ति नो वा न रक्षिता नस्त्वधृते महेशी। क्व त्वं वयं क्वेति विचिन्त्य सर्वं क्षमस्व नो देव्यपराधजालं। यदा यदा नो विपदो भवन्ति तदा तदा पालय पालयास्मान्। इति स्तुवत्सु त्रिदशेषु सद्यः कृपाश्रुनेत्रैव तिरोदधात। ततो जगद्देवि विभूतिपूर्णं बभूव धर्मिष्ठसमस्तजीवम्। त्वां संस्मरेयं न च वा स्मरेयं विपत्सु मा विस्मर मां विमूढं। रुदन् बिडालार्भकवन्न किञ्चित् शक्नोमि कर्तुं शुभधे नमस्ते।